श्रीगुरुभ्यो नमः। श्रीमद्धनुमद्भीममध्वान्तर्गतरामकृष्णवेदव्यासात्मकलक्ष्मीहयग्रीवाय नमः। अथ श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचिते श्रीमन्महाभारततात्पर्यनिर्णये श्रीरामचरिते बालकाण्डकथानिरूपणं नाम चतुर्थोऽध्यायः। अथाभ्यवर्धंश्चतुराः कुमारा नृपस्य गेहे पुरुषोत्तमाद्याः नित्यप्रवृद्धस्य च तस्य वृद्धिरपेक्ष्य लोकस्य हि मन्ददृष्टिम् निरीक्ष्य नित्यं चतुरः कुमारान् पिता मुदं सन्ततमापचोच्चम् विशेषतो राममुखेन्दुबिम्बमवेक्ष्य राजा कृतकृत्य आसीत्। तन्मातरः पौरजना अमात्या अन्तःपुरा वैषयिकाश्च सर्वे अवेक्षमाणाः परमं पुमांसं स्वानन्दतृप्ता इव सम्बभूवुः। ततः सुवंशे शशिनः प्रसूतो गाधीतिशक्रस्तनुजोऽस्य चासीत्। वरेण विप्रत्वमवापयोऽसौ विश्वस्य मित्रं स इहाजगाम। तेनार्थितो यज्ञरिरक्षयैव कृच्छ्रेण पित्रास्य भयाद्विसृष्टः जगाम रामः सह लक्ष्मणेन सिद्धाश्रमं सिद्धजनाभिवन्द्यः। अनुग्रहार्थं सरुषेरवापसलक्ष्मणोऽस्त्रं मुनितो हि केवलम् ववन्दिरे ब्रह्ममुखाः सुरेशास्तमस्त्ररूपाः प्रकटाः समेत्य। अथो जघानाशुशरेण ताटकां वराद्विधातुस्तदनन्यवध्याम् ररक्षयज्ञं च मुनेर्निहत्य सुबाहुमीशा न गिरा विमृत्युम्। शरेण मारीचमथार्णवेक्षिपद्वचो विरिञ्चस्य तु मानयानः अवध्यता तेन हितस्य दत्ता जघान चान्यान् रजनीचरानथ। तदा विदेहेन सुता स्वयंवरो विघोषितो दिक्षु विदिक्षु सर्वशः निधार्य तद्गाधिसुतानुयायी ययौ विदेहाननुजानुयातः। अथो अहल्यां पतिनाभिषप्तां प्रदर्शनादिन्द्रकृताच्छिलीकृतां स्वदर्शनान् मानुषतामुपेतां सुयोजयामास स गौतमेन। बलं स्वभक्तेरधिकं प्रकाशयन्ननुग्रहं च त्रिदशेष्वतुल्यम् अनन्यभक्तां च सुरेशकाङ्क्षया विधाय नारीं प्रययौ तयार्चितः। श्यामावदाते जगदेकसारे स्वनन्तचन्द्राधिककान्तिकान्ते सहानुजे कार्मुकबाणपाणो पुरीं प्रविष्टे तुतुषुर्विदेहजाः। पपुर्नितान्तं सरसाक्षिभृङ्गैर्वराननाब्जं पुरुषोत्तमस्य विदेहनारी नरवर्यसङ्घा यथा महापौरुषिकास्तदङ्घ्रिम्। तदा विदेहः प्रतिलभ्य रामं सहस्रनेत्रावरजङ्गविष्ठम् समर्चयामास सहानुजन्तं ऋषिं च साक्षाज्ज्वलनप्रकाशम्। मेने च जामातरमात्मकन्या गुणोचितं रूपनवावतारम् उवाच चास्मा ऋषिरुग्रतेजाः कुरुष्व जामातरमेनमाश्विति। साह चैनं परमं वचस्ते करोमि नात्रास्ति विचारणा मे शृणुष्व मेथापि यथा प्रतिज्ञा सुता प्रदानाय कृता पुरस्तात्। तपोमया चीर्णमुमापतेः पुरावरायुधावाप्तिधृतेन चेतसा समे ददौ दिव्यमिदं धनुस्तदा कथञ्चनाचाल्यमृते पिनाकिनम्। न देवदैत्योरगदेवगायका अलन्धनुश्चालयितुं सवासवाः कुतो नरास्तद्वरतो हि किङ्कराः सहानसैवात्र कृशन्ति कृच्छ्रतः। अधार्यमेतद्धनुराप्यशङ्करादहं नृणां वीर्यपरीक्षणे धृतः सुतार्थमेताञ्चकरप्रतिज्ञां ददामि कन्यां य इदं हि पूरयेत्। इतीरितां मे गिरमभ्यवेत्यदिते सुता दानवयक्षराक्षसाः समेत्य भूपाश्च समीपमाशु प्रगृह्य तच्चालयितुं न शेकुः। संस्विन्नगात्राः परिवृत्तनेत्रा दशाननाद्याः पतिता विमूर्च्छिताः तथापि मां दर्शयितुं न शेकुः सुता कृते ते वचनात् स्वयंभुवः।
पुरा हि मेदात् प्रभुरब्जजो वरं प्रसादितो मे तपसा कथञ्चन बलान्न ते कश्चिदुपैति कन्यकान् तदिच्छुभिस्तेन च धर्षणेति ततस्तु ते नष्टमदा इतो गताः समस्तशोह्यस्तन एव पार्थिवाः ततो ममायं परिपूर्यमानसं वृणोतु कन्यामयमेव मेऽर्थितः तथेति चोक्तो मुनिना स किङ्करैरनन्तभोगोपममाश्वथानयत् समीक्ष्य तद्वामकरेण राघवः सलीलमुद्धृत्य हसन्नपूरयत् विकृष्यमाणं तदनन्तराधसा परेण निस्सीमबलेन लीलया अभज्यता सह्यममुष्य तद्बलं प्रसोढुमीशं कुत एव तद्भवेत् समध्यतस्तत्प्रविभज्य लीलया यथेक्षुदण्डं शतमन्युकुञ्जरः विलोकयन् वक्त्रमृषेरवस्थितः स लक्ष्मणः पूर्णतनुर्यथा शशी तमब्जनेत्रं पृथुतुङ्गवक्षसं श्यामावदातं चलकुण्डलोज्ज्वलम् शशक्षतोत्थोपमचन्दनोक्षितं ददर्श विद्युद्वसनं नृपात्मजा अथोकराभ्यां प्रतिगृह्य मालामम्लानपद्माञ्जलजायताक्षी उपेत्य मन्दं ललितैः पदैस्तान् तदंस आसज्य पार्श्वतोऽभवत् ततः प्रमोदो नितराञ्जनानां विदेहपुर्यामभवत् समन्तात् रामं समालोक्य नरेन्द्रपुत्र्या समेतमानन्दनिधिं परेशम् लक्ष्म्या समेते प्रकटं रमेशे सम्प्रेषयामास तदाशुपित्रे विदेहराजो दशदिग्रथाय स तन्निशम्याशु तुतोष भूमिपः अथात्मजाभ्यां सहितः स भार्यो यौगजस्यन्दनपत्तियुक्तया स्वसेनयाग्रे प्रणिधाय धातृजं वसिष्ठमाश्वेव स यत्र मैथिलः समैथिलेनातितरां समर्चितो विवाहयामास सुतं मुदम्भरः पुरोहितो गाधिसुतानुमोदितो जुहाववह्निं विधिना वसिष्ठः तदा विमानावलिभिर्नभस्थलं दिदृक्षतां सङ्कुलमासनाकिनाम् सुरानकादुन्दुभयो विनेदिरे जगुश्च गन्धर्ववराः सहस्रशः विजानमाना जगतां हि मातरं पुरार्थितुन्नाययुरत्र देवताः तदा तु रामं रमयायुतं प्रभुं दिदृक्षवश्चक्रुरलन्नभस्थलम् यथा पुरा सागरजा स्वयंवरे सुमानसानामभवत्समागमः तथा ह्यभूत् सर्वदिवौकसान् तदा तथा मुनीनां सह भूभृतां भुवि प्रगृह्य पाणिं च नृपात्मजाया रराजराजीवसमाननेत्रः यथा पुरा सागरजा समेतः सुरासुराणाममृताब्धिमन्थने स्वलङ्कृतास्तत्र विचेरुरङ्गना विदेहराजस्य हि याश्च योषितः मुदा समेतं रमया रमापतिं विलोक्य रामाय ददौ धनं नृपः प्रियाणि वस्त्राणि रथान् सकुञ्जरान् परार्घ्यरत्नान्यखिलस्य चेशितुः ददौ च कन्यात्रयमुत्तमं मुदा तदा स रामावरजेभ्य एव महोत्सवन्तं त्वनुभूय देवता नराश्च सर्वे प्रययुर्यथागतम् पिता च रामस्य सुतैः समन्वितो ययावयोध्यां स्वपुरीं मुदा ततः तदन्तरे सोऽथ ददर्श भार्गवं सहस्रलक्षामितभानुदीधितिम् विभासमानं निजरश्मिमण्डले धनुर्धरन् दीप्तपरश्वधायुधम् अजानतां राघवमादिपूरुषं समागतं ज्ञापयितुं निदर्शनैः समाह्वयन्तं रघुपं स्पृधेव नृपो ययाचे प्रणिपत्य भीतः न मे सुतं हन्तुमिहार्हसि प्रभो वयोगतस्येत्युदितः स भार्गवः सुतत्रयन्ते प्रददामि राघवं रणे स्थितं द्रष्टुमिहागतोऽस्म्यहम् स इत्थमुक्त्वा नृपतिं रघुत्तमं भृगुत्तमः प्राह निजान्तनुं हरिः अभेदमग्न्येष्वपि दर्शयन् परं पुरातनोऽहं हरिरेष इत्यपि शृणुष्व राम त्वमिहोदितं मया धनुर्द्वयं पूर्वमभून्महाद्भुतम् उमापतिस्त्वेकमधारयत्ततो रमापतिश्चापरमुत्तमोत्तमम्
तदा तु लोकस्य निदर्शनार्थिभिः समर्थितौ तौ हरिशङ्करौ सुरैः रणे स्थितौ वां प्रसमीक्षितुं वयं समर्थयामोऽत्र निदर्शनार्थिनः। ततो हि युद्धाय रमेशशङ्करौ व्यवस्थितौ ते धनुषि प्रगृह्य यतोऽन्तरस्यैष नियामको हरिस्ततो हरोऽग्रेस्य शिलोपमोऽभूत्। शशाकनैवाथ यदाभिवीक्षितुं प्रस्पन्दितुं वा कुत एव योद्धुम् शिवस्तदा देवगणाः समस्तशस्यशंसुरुच्चैर्जगतो हरेर्बलम्। यदीरणेनैव विनैष शङ्करः शशाकनप्रश्वसितुं च केवलम् किमत्र वक्तव्यमतो हरेर्बलं हरात्परं सर्वत एव चेति। ततः प्रणम्याशु जनार्दनं हरः प्रसन्नदृष्ट्या हरिणाभिवीक्षितः जगामकैलासममुष्य तद्धनुस्त्वया प्रभग्नं किल लोकसन्निधौ। धनुर्यदन्यद्धरिहस्तयोग्यं तत्कार्मुकात् कोटिगुणं पुनश्च वरं हि हस्ते तदिदं गृहीतं मया गृहाणैतदतो हि वैष्णवम्। यदीदमागृह्य विकर्षसि त्वं तदा हरिर्नात्र विचार्यमस्ति इति ब्रुवाणः प्रददौ धनुर्वरं प्रदर्शयन् विष्णुबलं हराद्वरम्। प्रगृह्य तच्चापवरं स राघवश्चकार सज्जन्निमिषेण लीलया चकर्षसन्धाय शरं च पश्यतः समस्तलोकस्य च संशयन्नुदन्। प्रदर्शिते विष्णुबले समस्तशो हराच्च निःसङ्ख्यतया महाधिके जगादमेघौघगभीरया गिरा स राघवं भार्गव आदिपूरुषः। अलम्बलन्ते जगतोऽखिलाद्वरं परोऽसि नारायण एव नान्यथा विसर्जयस्वेह शरं तपोमये महासुरे लोकमये वराद्विभोः। पुरा तुलो नाम महासुरो भवद्वरात् स तु ब्रह्मण आपलोकताम्। पुनश्च तं प्राह जगद्गुरुर्यदा हरिर्जितस्याद्धि तदैव वध्यसे। अतो वधार्थं जगदन्तकस्य सर्वाजितोऽहं जितवद्व्यवस्थितः इतीरिते लोकमये स राघवो मुमोच बाणं जगदन्तके सुरे। पुरावरोनेन शिवोपलम्भितो मुमुक्षया विष्णुतनुप्रवेशनम् स तेन रामोदरगो बहिर्गतस्तदाज्ञयैवाशु बभूव भस्मसात्। इतीव रामाय स राघवः शरं विकर्षमाणो विनिहत्य चासुरम् तपस्तदीयं प्रवदन्मुमोद तदीयमेव ह्यभवत्समस्तम्। निरन्तरानन्दविबोधसारः स जानमानोऽखिलमादिपूरुषः वदन् शृणोतीव विनोदतो हरिः स एक एव द्वितनुर्मुमोद। सचेष्टितं चैयवनिजाश्रयस्य जनस्य सत्तत्त्वविबोधकारणम् विमोहकं चान्यतमस्य कुर्वंश्चिक्रीड एकोऽपि नरान्तरे यथा। ततः स कारुण्यनिधिर्निजे जने नितान्तमैक्यं स्वगतं प्रकाशयन् द्विधेव भूत्वा भृगुवर्य आत्मना रघूत्तमेनैक्यमगात्समक्षम्। समेत्य चैक्यं जगतोऽभिपश्यतः प्रणुद्य शङ्कामखिलाञ्जनस्य प्रदाय रामाय धनुर्वरं तदा जगाम रामानुमतो रमापतिः। ततो नृपोत्यर्थमुदाभिपूरितः सुतैः समस्तैः स्वपुरीमवापः। रेमेऽथ रामोऽपि रमास्वरूपया तयैव राजात्मजया हि सीतया यथा पुरा श्रीरमणश्रिया तया रतो नितान्तं हि पयोब्धिमध्ये तथा त्वयोध्यापुरगो रघुत्तमोऽप्युवासकालं सुचिरं रतस्तया। इमानि कर्माणि रघुत्तमस्य हरेर्विचित्राण्यपि नाद्भुतानि दुरन्तशक्तेरथ चास्य वैभवं स्वकीयकर्तव्यतयानुवर्ण्यते। इति श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचिते श्रीमन्महाभारततात्पर्यनिर्णये श्रीरामचरिते बालकाण्डकथानिरूपणं नाम चतुर्थोऽध्यायः। श्रीमध्वेषार्पणमस्तु।